भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु।
जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं
सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु। जीवयामास भर्तारं मृत्युं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यमे प्रयच्छतु।